सिद्धान्ते शुक्तिरजतज्ञाने नातिप्रसङ्गः तर्हि साक्षात् संप्रयोगजन्यत्वम् इत्येव लक्षणमस्तु। किमर्थं तत्सतोः व्यत्ययः कृतः इति प्रश्ने सत्यम् इति आरभ्य किमुक्तं शुक्तिरजतज्ञाने अतिप्रसङ्गः नास्ति। पीतशङ्खद्विचन्द्रादि ज्ञानेषु अतिव्याप्तिर्भवति साक्षात् संप्रयोगजन्यत्वात्। तत्र तत्सतोः व्यत्ययः क्रियते चेत् तत्र अतिव्याप्तिर्नास्ति। एवं शुक्तिरजतज्ञानेऽपि अतिव्याप्तिर्भवति। कथं? रजताकारः स्मृतः तेन आकारेण सन्निहितस्य शुक्तिशकलस्य तादात्म्यग्रहणं वर्तते। इदं रजतम् इति रजततादात्म्यं गृह्यते। तच्च तादात्म्यग्रहणम् अनुपरत इन्द्रियव्यापारस्य भवति। इन्द्रियव्यापारः अनुवर्तते। इन्द्रियव्यापारः अनुवर्तते चेदेव इदं तादात्म्यग्रहणमस्ति। तदानीम् इन्द्रियव्यापारः उपरतः गतः इति नास्ति। इन्द्रियव्यापारः अनुवर्तते। एवञ्च अनुपरत इन्द्रियव्यापारस्य यत् तादात्म्यग्रहणं तत् साक्षात् संप्रयोगजमेव भवति। साक्षात् इन्द्रियसंप्रयोगेनैव भवति। एवञ्च उभयत्रापि अतिव्याप्तिर्भवत्येव। साक्षात् संप्रयोगजत्वम् उच्यते चेत् तत् आभासेऽपि वर्तते। पीतशङ्खः इति आभासे, द्वौ चन्द्रौ इति आभासे, इदं रजतमिति आभासे च वर्तते एव। अस्तु, इदानीं प्रश्नः तत्सतोः व्यत्यासः क्रियते चेत् कथं वारणम् इति चेत् स्वयमेव वदति। किम् इदानीं लक्षणं? सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म इत्यस्ति। तत्संप्रयोगे इति व्यत्ययः कृतः। तत् इति तृतीयान्तम् अव्ययम्। तेन इन्द्रियाणां संप्रयोगे इति वर्तते। तेन नाम यदाभासं विज्ञानं तेन। शुक्तिरजतज्ञानस्थले यदाभासं विज्ञानं रजताभासं विज्ञानं रजतम् इति विज्ञानं भवति। तेन इन्द्रियसन्निकर्षः नास्ति किल। शुक्तिशकलेन किल इन्द्रियसन्निकर्षः वर्तते। पीतशङ्खः इत्यत्रापि तथैव पीतत्वेन आभासः भवति। पीतत्वेन इन्द्रियसन्निकर्षः नास्ति किल। पीतत्वेन यदा इन्द्रियसन्निकर्षः नास्ति। अत्र कश्चित् प्रश्नः भवति, पीतत्वेन इन्द्रियसन्निकर्षः कुतः नास्ति? अयम् अनुभूयमान आरोपः इति उच्यते किल। अयम् अनुभूयमानः आरोपः, अनुभूयमानस्य आरोपः अयम् इति उच्यते किल। तर्हि पीतशङ्खः इत्यत्र कुतो नास्ति? पीतत्वेन कुतः नास्ति इत्युक्तौ साक्षात् संप्रयोगः नास्ति। तेन साक्षात् संप्रयोगः अपेक्षितः। यदा भासं विज्ञानं तेन साक्षात् संप्रयोगः अपेक्षितः इति। साक्षात् संप्रयोगः नास्ति। तत्र पीतत्वं किन्निष्ठं? पित्तद्रव्यनिष्ठं। पित्तद्रव्यं कुत्र अस्ति? पित्तद्रव्यं पुरोवर्तिनि शङ्खे लिप्तमस्ति। शङ्खे पित्तद्रव्यं लिप्तमस्ति। तत्र पीत रूपम् अस्ति। पित्तद्रव्यं तु प्रत्यक्षं भवतु, परन्तु शङ्खेन साक्षात् संप्रयोगः। तत्र पित्तद्रव्यम् अस्ति, तत्र पीतिमा वर्तते। साक्षात् संप्रयोगजन्यत्वं नास्ति इति। भाष्ये तु आभास प्रदर्शनार्थं शुक्तिकारजतज्ञानोदाहरणम् इति अनवद्यम्। आभास प्रदर्शनार्थं शुक्तिकारजतज्ञान उदाहरणं भाष्ये प्रदर्शितम् इति। तत्संप्रयोगजत्व अतत्संप्रयोगजत्वे कथं विविच्येते? इदं प्रत्यक्षं तत्संप्रयोगजम्, इदञ्च तत्संप्रयोगजं न इति कथं ज्ञायते इति चेत् उच्यते। ज्ञानस्वरसादेव विषयस्य तथात्वम् अध्यवसीयते। ज्ञानस्य इदं स्वारस्यं।
ज्ञानं जातं चेत् प्रमाणमेव भवति, प्रमाणमेव जायते। अतः ज्ञानस्वरसादेव किं ज्ञायते, तथा विषयस्य तथात्वम् अवसीयते। ज्ञानं जातं चेत् यथार्थमेव जायते, विषयस्य तथात्वं यदाकारं ज्ञानं तथैव विषयः वर्तते इति तु ज्ञायते। अन्यथात्वं कथं ज्ञायते इति चेत् कारणदोषज्ञानात् अर्थ अन्यथात्वज्ञानाद्वा अवगन्तव्यम्। इदं तु प्रसिद्धं। सामान्यतः ज्ञानं यदा ज्ञायते प्रमाणमित्येव ज्ञायते। इदं ज्ञानम् अन्यथा भवति, अप्रमाणं भवति, व्यभिचारी भवति इति कथं ज्ञातव्यम् इति चेत् कारणदोषज्ञानात् ज्ञातव्यम्। कारणदोषज्ञानात् ज्ञातव्यम्। कारणदोषः अस्ति चेत् ज्ञातव्यम्। अर्थ अन्यथात्वज्ञानाद्वा ज्ञातव्यम्। अर्थ अन्यथात्वज्ञानं यदि भवति तदानीम् अपि ज्ञातुं शक्यते। कारणदोषज्ञानात् अर्थ अन्यथात्वज्ञानाद्वा, अर्थ अन्यथात्वज्ञानाद्वा तद् अन्यथात्वम् अवगन्तव्यम् इति। अतः यत्र प्रयत्नेन अन्विष्यमाणोऽपि कारणदोषः बाधकज्ञानं वा नोपलभ्यते तत् प्रमाणं वितरिच्च अप्रमाणम्। प्रयत्नेन अन्विष्यमाणोऽपि कारणदोषो वा बाधकज्ञानं वा नोपलभ्यते तत् प्रमाणं वितरिच्च अप्रमाणम् इति। तत्र प्रश्नः वर्तते, प्रामाण्यं तर्हि परतो गृह्यते वा? ज्ञानं जातं तदनन्तरं प्रयत्नेन अन्वेषणं करोति, किम् अन्वेषणं करोति? दोषः अस्ति वा, कारणदोषः अस्ति वा, चक्षुरादौ दोषः अस्ति वा, अथवा बाधकज्ञानं किमपि अस्ति वा इति अन्वेषणं करोति। अनन्तरम् इदं ज्ञानं प्रमा इति अवगम्यते वा? तथा नास्ति। तत्र ज्ञानं जातं चेत् प्रथमतः ज्ञानं यदा गृह्यते तदानीं तावत् प्रमात्वमपि गृह्यते एव, परन्तु ततः परं दार्ढ्यार्थम् इदम् उच्यते। यदि शङ्का भवति चेत् तदानीम् उच्यते कारणदोषोऽपि नास्ति, बाधकज्ञानमपि नास्ति, कथमस्य प्रामाण्यम् इति। चोदनार्थज्ञानस्य तु उभयाभावात् सिद्धं प्रामाण्यम् इति। चोदनार्थज्ञानस्य उभयमपि नास्ति। चोदना नाम विधि, चोदना च उपदेशश्च विधिश्च एकार्थवाचिनः। चोदना चोपदेशश्च विधिश्च एकार्थवाचिनः। तत्र चोदनार्थज्ञानम् अस्ति किल, चोदनायाः योऽर्थः, तदर्थज्ञानं दुष्टकारणजन्यमपि नास्ति, बाधकज्ञानसहितमपि नास्ति इति कृत्वा सिद्धं प्रामाण्यम् औत्पत्तिकसूत्रं जातं। परन्तु औत्पत्तिकसूत्रशेषतया बहु विचारः क्रियते। ननु सर्व एव निरालम्बनः इत्यादिना पूर्वोक्त हेतुद्वय आक्षेप निमित्त मिथ्यात्वाक्षेपेण शून्यवादी प्रत्यवतिष्ठते। तत्र योगाचार मतम् इदानीम् आरभ्यते। सर्व एव निरालम्बनः स्वप्नवत् प्रत्ययः इति भाष्यम्। पूर्वोक्त हेतुद्वय आक्षेप, हेतुद्वयं किमस्ति? कारणदोष बाधक प्रत्ययौ। अत्र नस्तः इति हेतुद्वयम् उक्तं। कारणदोषाभावः बाधक प्रत्ययाभावः इति हेतुद्वयम् उक्तम्। इदं हेतुद्वयम् आक्षिप्यते। तद् आक्षेप निमित्त मिथ्यात्वाक्षेपः। हेतुद्वयम् आक्षिप्यते चेत् तेन किं भवति? मिथ्यात्वं सम्भवति। मिथ्यात्वं नाम भ्रमत्वं। चोदनार्थज्ञाने भ्रमत्वं सम्भवति। भ्रमत्वं तु आक्षिप्यते। एवं भ्रमत्वं तया आक्षेप्तुं न शक्यते। निमित्त मिथ्यात्व आक्षेपेण भ्रमत्वम् आक्षिप्यते। तर्हि किं चोदनार्थज्ञानस्य प्रमात्वं स्वीक्रियते वा? न, एतन्मुखेन मिथ्यात्वम् इति तु नास्ति। मिथ्यात्वं प्रति भ्रमत्वं प्रति कारणदोषबाधकप्रत्ययौ कारणम् इति न मन्यताम्। कारणदोषः नास्ति, बाधकप्रत्ययः नास्ति, अतः मिथ्या न इति सिद्धान्तिना उक्तम्। बौद्धः वदति कारणदोषबाधकप्रत्ययाभ्यां मिथ्यात्वमिति न मन्वीथाः, भ्रमत्वं तु अन्यथा मया साध्यते इति शून्यवादी बौद्धः प्रत्यवतिष्ठते इति। तत्र
तत्र निरालंबनवादी भवति सर्व एव निरालंबनः इति निरालंबनवादी योगाचारः तत्र शून्यवादी सर्वशून्यवादी सः अस्ति किल माध्यमिकः इति व्यवस्था परन्तु अत्र शून्यवादी इति शब्देन योगाचारः उच्यते बाह्यार्थ शून्यवादी भाष्ये शून्यस्तु इति प्रयोगः कृतः तथैव उपपादयति पश्यन्तु तथा हि यत्र कारणदोष ज्ञानं बाधक ज्ञानं वा तत्र मिथ्यात्वं नाम तत्र मिथ्यात्वं ज्ञायते इत्यर्थः कारणदोषेण कारणदोषेण मिथ्यात्वं तु स्वतः भवति तत्र परन्तु ज्ञायते कथं कारणदोष ज्ञानेन बाधक ज्ञानेन वा मिथ्यात्वं ज्ञायते अन्यत्र सत्यत्वम् इति व्यवस्था नोपपद्यते सर्वज्ञानानां मिथ्यात्वात् सर्वाणि ज्ञानानि मिथ्याभूतानि भवन्ति इति वदति सर्वमेव हि ज्ञानम् आत्मांश पर्यवसितम् अनादि वासनावशात् आत्मानमेव बाह्यतया अध्यवस्यत् मिथ्यैव बौद्धमतस्य संग्रहायं सर्वमपि ज्ञानम् आत्मांश पर्यवसितं नाम स्वप्रकाशम् इत्यर्थः आत्मांश पर्यवसितं ज्ञानं स्वप्रकाशं भवति अनन्तरम् अनादिवासनावशात् वासना नाम संस्कारः विलक्षण प्रत्यय प्रवाहः इति तैरुक्तमस्ति ज्ञानानां कश्चन क्रमः वर्तते संतानेषु बहु भेदाः सन्ति सर्वमेव हि ज्ञानम् आत्मांश पर्यवसितम् अनादिवासनावशात् आत्मानमेव बाह्यतया अध्यवस्यत् वासना नाम संस्कारः न हि संस्कारः ज्ञानापेक्षया अतिरिक्त कश्चन पदार्थः यथा ज्ञानापेक्षया अतिरिक्त पदार्थः तेषां मते नास्ति तर्हि संस्कारो नाम कः संस्कारो नाम विलक्षण संतानो नाम तत्र अस्माकं भाषायां वरिसै इत्युच्यते कश्चन क्रमः ज्ञानानां कश्चन क्रमः संतानो भवति स एव क्रमः अनादिवासना इत्युच्यते तद्वशात् आत्मानमेव स्वमेव आत्मानं नाम चेतनः न ज्ञानं स्वमेव बाह्यतया अध्यवस्यति अतः ज्ञानं मिथ्या भवति स्वं बाह्यत्वेन गृह्णाति चेत् मिथ्या किल भवति कथं पुनरात्मांश पर्यवसायित्वं गम्यते अनुमानात् आत्मांश पर्यवसायित्वं ज्ञानस्य कथं गम्यते इति चेत् अनुमानात् गम्यते अनुमानमत्र प्रमाणं बाह्ये च प्रवृत्ति असामर्थ्यात् ज्ञानं तावत् आन्तरं वस्तु आन्तरं नाम किं शरीरं तस्य अन्तः इत्यादिकं भवद्भिः स्वीक्रियते वा इति न प्रष्टव्यं ज्ञानं तु बाह्यं वस्तु नास्ति तत्तु बाह्ये कथं प्रवर्तते यथा च असामर्थ्यं तथा वक्ष्यामः आन्तरस्य ज्ञानस्य बाह्यपदार्थे सामर्थ्यं नास्ति स्पर्शो नास्ति ज्ञानं विषयं कथं स्पृशति आन्तरत्वात् अतः ज्ञानं बाह्यतया अध्यवस्यते कथम् इदं नीलम् इदं पीतम् इति अध्यवसायः इदम् इति तु बाह्यत्वम् इदम् इत्यनेन बाह्यत्व उल्लेखः क्रियते सम्प्रति अनुमानम् उच्यते इदानीम् अनुमानं पश्यामः स्तम्भादि प्रत्ययाः स्वांशमेव बाह्यतया अध्यवस्यन्तः मिथ्याभूताः प्रत्ययत्वात् स्वप्न प्रत्ययवत् शुक्तिका रजतादि प्रत्ययवच्च स्तम्भादि प्रत्ययाः स्वांशमेव न स्वमेव इत्यर्थः अंशांशी भावः कोऽपि नास्ति स्वमेव बाह्यतया अध्यवस्यन्तः मिथ्याभूताः प्रत्ययत्वात् स्वप्न प्रत्ययवत् शुक्तिका रजतादि प्रत्ययवच्च तत्र स्वप्न प्रत्ययः मिथ्या इत्यत्र विवादः नास्ति स्वप्न प्रत्ययः मिथ्या इत्यत्र विवादः नास्ति स्वप्न ज्ञानं तु भ्रमः इत्यत्र विवादः नास्ति यतः तदेव ज्ञानं सर्वैरपि दृष्टान्ते क्रियते शुक्तिका रजतादि प्रत्ययवच्च
तत्र स्वाप्रज्ञानं सत्यम् इति तु अस्माकं तत्र विशिष्टाद्वैतीनाम् अभिप्रायः। माध्वः अपि तथैव वदन्ति। परन्तु इदम् अनुमानं यदा प्रवृत्तं तदानीं तु तन्मतं नास्ति, तदपि मन्तव्यं। शुक्तिका रजतादि प्रत्ययवच्च, अतः स्वाप्रज्ञानं मिथ्या इत्यत्र तु सम्मतिः वर्तते। शुक्तिका रजतादि प्रत्ययवच्च, शुक्तिका रजतादि ज्ञानमपि मिथ्या इति स्वीक्रियते। स्वप्नादि प्रत्ययस्य हि यथावगम्यमान बाह्यार्थाभावात् देशांतर कालांतरवर्तिनांच सन्निहित देशकालतया प्रतिभासा संभवात् क्वचित् कदाचिदपि असंभवतां स्वशिरश्छेदादीनां स्वप्ने प्रतिभासाद् अवश्यं स्वात्मानमेव बहिर्वत् गृह्णन्ति इति अभ्युपगन्तव्यम्। तदेव वदति स्वाप्नप्रत्ययः वर्तते यथा अवगम्यमान बाह्यार्थ अभावात्। स्वप्ने तावत् अस्माकं शरीरम् अत्यन्तं सुन्दरतया अवगम्यते इति मन्यता। यथा अवगम्यते तथा तु तत्र बाह्यार्थः अस्माकं शरीरं नास्ति। केषाञ्चित् भवति चेत् तथा अन्यः दृष्टान्तः भवितुमर्हति। मम दृष्टान्तः कृतः। यथा अवगम्यमान बाह्यार्थः नास्ति। अनन्तरं देशान्तर कालान्तरवर्तिनः पदार्थाः सन्निहित देशकालतया प्रतिभासन्ते। क्वचित् कदाचिदपि असंभवतां स्वशिरश्छेदादीनां, कदाचिदपि न संभवति। स्वशिरश्छेदं स्वयमेव पश्यति। एतत् सर्वमपि वर्तते। अतः अवश्यं स्वात्मानमेव बहिर्गृह्णन्ति। स्वात्मानमेव स्वाप्नप्रत्ययः स्वमेव बहिर्गृह्णाति। स्वात्मानमेव बहिर्गृह्णाति स्वाप्नप्रत्ययः इति अवगन्तव्यम्। अतः तत्सामान्यात् जाग्रज्ञानानामपि स्वांशपर्यवसायित्वात् मिथ्यात्वं। तत्सामान्यात् तत्सादृश्यात् इति। अत्र पश्यन्तु, स्तम्भादिप्रत्ययाः मिथ्याभूताः इति प्रतिज्ञा। प्रत्ययत्वात् इति हेतुवाक्यं स्वाप्नप्रत्ययवत् इति उक्तमस्ति। तत्र अवयवत्रयमेव उक्तमस्ति। अत्र मीमांसकाः अवयवत्रयवादिनः। तत्र अवयव उदाहरणपर्यन्तां यद्वोदाहरणादिकाम्, उदाहरणपर्यन्तम् इति वा यद्वोदाहरणादिकं, तत्र अवयवत्र वयं त्र्यवयवं ब्रूमः इति श्लोकः। अवयवत्रयमेव एतैः स्वीक्रियते, पञ्चावयवाः एतैः न स्वीकृताः। अस्तु, अतः स्वांशपर्यवसायित्वात् मिथ्यात्वम् अत्र अभिधीयते। न तावत् स्वाप्नादिप्रत्ययाः स्वांश अवलम्बनाः। स्वप्नादिप्रत्ययाः स्वांश अवलम्बनाः इति कथं? तेपि बाह्यार्थमेव अन्यथा सन्तमेव अन्यथा गृह्णन्ति इति वक्ष्यामः। स्वाप्नप्रत्ययः स्वांशमेव बाह्यतया गृह्णाति इति न। तेपि प्रत्ययाः बाह्यार्थमेव अन्यथा सन्तम् अन्यथा गृह्णन्ति। भवतु वा तत्र आत्मख्यानं नैतावता नीलादिप्रत्ययः तथा भवितुमर्हन्ति। स्वाप्नप्रत्ययः स्वमेव बाह्यतया गृह्णाति इति अस्तु, तथा वस्तुतः नास्ति। स्वाप्नप्रत्ययः यथा शुक्तिका रजतज्ञानं तथैव, शुक्तिका रजतज्ञानं यथा तथैव स्वाप्नप्रत्ययः भवति। यदि भवान् स्वाप्नप्रत्ययः स्वांशग्राही इति वदति तथापि चिन्ता नास्ति। तथापि लौकिकाः नीलादिप्रत्ययाः स्वांशग्राहिणः इति वक्तुं न शक्यते। कथम् इति चेत् तत्र हि नीलमिदं पीतमिदं स्तम्भोऽयं घटोऽयम् इत्येवम् इदमाकारास्पदीभूतं बाह्यं नीलादि प्रत्यक्षेण अवगम्यमानं न शक्यम् अनुमानेन अपन्नोतुम्। इदं नीलम् इदं पीतम् इति इदं त्वेन बाह्यतया अवगम्यमानं भवति। नीलादिकम् इदं नीलम् इदं पीतम् इति बाह्यतया प्रत्यक्षेण अवगम्यमानम् अनुमानेन अपन्नोतुम् अशक्यम्। कथम् अनुमानेन अपन्हूयते? आत्मग्राहित्वे हि अहं नीलम् इति स्यात्। इदं नीलम् इति प्रत्ययः भवति। तत्र बाह्यतया
बाह्यतया नीलादिकम् अवगम्यते। तत्र नीलाद्याकारः स्वाकारः इति सः मन्यते। किञ्चित् अहं विवृणोमि। नीलाद्याकारः वर्तते किल, अयम् आकारः ज्ञानस्य आकारः। ज्ञानस्यायं नीलाद्याकारः इदम् इति बाह्यवृत्तितया अवगम्यते, बहिः पदार्थवृत्तितया अवगम्यते इति तेषां प्रक्रिया। परन्तु एते वदन्ति इदं नीलम् इति बाह्यं नीलादिकं प्रत्यक्षेण अवगम्यते। भवता इदं नीलादिकं, पुनः वदामि, भवता अयं नीलाद्याकारः ज्ञाननिष्ठः इदम् इति बाह्यतया पुरोवर्तितया अवगम्यते इत्युच्यते। कथम् उच्यते? अनुभवस्तु कथं वर्तते? बाह्यः नाम पुरोवर्ति पुरोवर्ति नीलादि आकारः इत्येव अनुभवः। अनुभवः तथा वर्तते। तम् अनुभवम् अनुमानेन अपन्नोतुं कथं शक्नोति? यदि यदि नीलाद्याकारः ज्ञानगतः तर्हि भवतां मते ज्ञानमेव आत्मा, आत्मा इति ज्ञानापेक्षया भिन्नं नास्ति। तर्हि अहं नीलमिति स्यात्। तदेवं प्रत्यक्षमेव बाह्यार्थम् उपस्थाप्य तद् अपन्नवप्रवृत्तस्य अनुमानस्य उदयं निरुणद्धि। प्रत्यक्षं तु सर्वतो बलीयः। प्रत्यक्षं बाह्यार्थम् उपस्थापयति। प्रत्यक्षेण उपस्थापितः यः बाह्यार्थः तं बाह्यार्थम् अपन्नोतुं प्रवृत्तं यत् बौद्धानाम् अनुमानं, तद् अनुमानं तावत् उदेतुमेव नालं, तस्य उदयमेव प्रत्यक्षं तावत् बाधते। अग्निः उष्णः इति प्रत्यक्षम् अस्ति चेत् अग्निः शीतः इति अनुमानस्य प्रवृत्तिः न संभवति। स्वप्नादिषु तु बाधकेन ज्ञानान्तरेण बाह्य सद्भाव निराकरणात् युज्येत आत्मख्यातिः। अस्तु, स्वप्ने तावत् आत्मख्यातिः भवतु। आत्मख्यातिः इति नाम ख्याति विचारे बौद्धानां योगाचाराणां ख्यातिः आत्मख्यातिः इति उच्यते। स्वप्नादिषु तु बाधकेन ज्ञानान्तरेण, बाधकं ज्ञानान्तरं वर्तते, तेन ज्ञानान्तरेण बाह्य सद्भाव निराकरणात् स्वप्नादिषु बाह्य सद्भावः निराक्रियते। यतः बाह्य सद्भावः अनुपलब्ध्या भवति। स्वप्ने बाह्य पदार्थाः न सन्ति इति अस्माभिः प्रमाणान्तरेण ज्ञातुं शक्यते। तत्र आत्मख्यातिर्भवतु। आत्मा नाम ज्ञानं, ज्ञानमेव बाह्यतया गृह्यते इति भवतु तत्र। परन्तु न तु इह तथा बाधकमस्ति। अत्र किमपि बाधकमस्ति वा? इदं नीलम् इति ज्ञानं जातं, नेदं नीलम् इति ज्ञानमस्ति वा? नीलं पुरोवर्ति न इति ज्ञानमस्ति वा? अथवा इदं नीलं न इति वर्तते वा? किमपि नास्ति। अतः युज्येतात्मज्ञाति इति अर्धाङ्गीकारे एव युज्येत अभ्युपगमवादः इति उच्यते। अभ्युपगमसिद्धान्तः, अभ्युपगमसिद्धान्तः इति कश्चित्। तत्र न्यायभाष्ये उदाहरणम् उक्तं। तत्र शब्दः नित्यः अनित्यो वा इति विचारे सति मीमांसकाः शब्दः नित्यः इति वदति, नैयायिकास्तु शब्दः अनित्यः इति वदति। तदानीं तदर्थं विचारः क्रियते, शब्दः द्रव्यं वा न वा इति। मीमांसकस्तु शब्दो द्रव्यम् इति वदति। तदानीम् उच्यते अस्तु तावत् द्रव्यं शब्दः तथापि अनित्यः। भाष्यं द्रव्यत्वम् अङ्गीक्रियते चेदपि शब्दस्य तावत् नित्यत्वं नास्ति इति उच्यते किल। द्रव्यत्वं तु नैयायिकस्य इष्टं वा नेष्टं अभ्युपगमसिद्धान्तः इति उच्यते। तथा प्रकृतेपि स्वाप्नज्ञानस्य आत्मांशग्राहित्वं स्वीक्रियताम्। तथापि बाह्यपदार्थ एव नास्ति इति वक्तुं न शक्यते। न च अनुमानम् अलं बाधितुम् इत्युक्तम्। अनुमानं तावत् प्रत्यक्षं बाधितुं न शक्नोति इति दूषणसहस्रञ्च अस्य अनुमानस्य वार्तिके प्रपञ्चितमिति उपरम्यते। दूषणसहस्रं तावत् अस्माभिः गणितुं न शक्यते। वार्तिके तावत् बहूनि दूषणानि उक्तानि। तत्र संवृत्ति सत्यत्वं, तत्र
परमार्थ सत्यत्वमिति सत्यत्वद्वयं तेषां वर्तते। द्वे सत्त्वे समुपाश्रित्य बुद्धानां धर्मदेशनाः लोकसंवृत्ति सत्यत्वं सत्त्वञ्च परमार्थतः इति आरभ्य संवृत्ति सत्यत्वं संवृत्ति सत्यत्वम् इति संवृत्ति सत्त्वं परमार्थ सत्त्वम् इति सत्त्वद्वयं तैः स्वीक्रियते, सत्ताद्वयं स्वीक्रियते। तदाश्रित्य बौद्धानां मतं प्रवृत्तं। वार्तिके बौद्धमतखण्डनं बहु वर्तते। वार्तिके बौद्धमतखण्डनं वर्तते। शास्त्रदीपिकायामेव अद्वैतमतखण्डनं वर्तते। वार्तिके अद्वैतमतखण्डनं तथा प्रसिद्धं नास्ति। कुत्रचित् तथा व्याख्यानं कृतमस्ति न्यायवार्तिके, न्यायरत्नाकरे इदं वेदान्तिनां मतम् इति। बौद्धानां मतमे तत्र बहु खण्डितम् अस्ति। एवम् अनुमाने प्रत्यक्षविरोधेन निराकृते, एवम् अनुमानं प्रत्यक्षविरोधेन निराकृतं। तदानीं प्रत्यक्षस्य बहिःप्रवृत्तौ सामर्थ्यं नास्ति इत्येवं पूर्वोक्त आक्षेपेण शून्यस्तु इत्यादिना स एव शून्यवादी पुनः प्रत्यवतिष्ठते। प्रत्यक्षस्य बहिःप्रवृत्तौ सामर्थ्यं नास्ति इति पूर्वोक्त आक्षेपम् आश्रित्य शून्यवादी योगाचारः पुनः प्रत्यवतिष्ठते। शून्यवादी इति माध्यमिकस्य नाम। अत्र तु शून्यवादी इति शब्दः बाह्यार्थशून्यवादिनं योगाचारं वक्ति। शून्यस्तु तद् इह एवं चिन्त्यते। यदिदं नीलमिदं पीतमिदं इति नीलाद्याकारं वस्तु प्रथते तत् किं विज्ञानमेव तथा प्रथते किं वा बाह्यं वस्तु इति। इदं नीलम् इदं पीतम् इति नीलाद्याकारं वस्तु प्रथते किल, तत् विज्ञानमेव तथा भासते वा बाह्यं वस्तु भासते वा इति विचारः। तदर्थमिदं विचार्यते। किं विज्ञानं प्रत्यक्षम् उत अनुमेयं। प्रत्यक्षं नाम विषयदृष्ट्या प्रत्यक्ष विषयो वा अनुमान विषयो वा। प्रत्यक्षत्वे सति विज्ञानस्य प्रत्यक्षत्वे सति निराकारस्य प्रत्यक्षं न भवति। लोके घटपटादिकम् अस्माभिः दृश्यते। आकाररहितस्य घटपटादेः प्रत्यक्षं भवति वा? आकाररहितस्य घटपटादेः प्रत्यक्षत्वं तु न भवति। निराकारस्य प्रत्यक्षग्रहणं न संभवति। तर्हि यत् पुरतः गृह्यते तत्र किं भवति, यत् पुरतः गृह्यते तस्य आकारः लोके दृष्टः। आकाररहितं वस्तु न गृह्यते। ज्ञानं प्रत्यक्षं चेत् आकारो वक्तव्यः। एक एव आकारः अस्माभिः गृह्यते। इदं नीलम् इति ज्ञानस्य आकारः। नीलाकारः एक एव गृह्यते। ज्ञानं प्रत्यक्षम् इत्युच्यते। ज्ञानं प्रत्यक्षम् इत्युच्यते। ज्ञानस्य कश्चन आकारः अपेक्षितः। अयं नीलाकारः ज्ञानस्य एव, न तु घटादेः बाह्यपदार्थस्य। अयं नीलः इति ज्ञानं भवति। नीलाकारः तत्र उल्लिखितो वर्तते। उल्लिखितः अयं नीलाकारः किं बाह्यपदार्थस्य उत ज्ञानस्य इति प्रश्नः। ज्ञानस्यैव अयम् आकारः इति समाधानम्। अन्यथा ज्ञानस्य प्रत्यक्षं न संभवति। ज्ञानविषयकं प्रत्यक्षं न संभवति। ज्ञानं स्वप्रकाशमिति तैः स्वीक्रियते। ज्ञानस्य आकारः अपेक्षितः। अस्तु, ज्ञानस्य नीलाकारः भवतु, विषयस्यापि नीलाकारः भवतु इति चेत् एक एव आकारः उपलभ्यते। स आकारः प्राथमिकस्य ज्ञानस्य एव वक्तव्यः। ज्ञानं हि भासते प्रथमतः, अनन्तरं किल विषयः अस्माभिः तत्र उपपादनीयः। ज्ञानेन हि विषयस्य उपस्थापनं सर्वैरपि दार्शनिकैः उच्यते। ज्ञानेन हि विषयस्य उपस्थापनं सर्वैः दार्शनिकैः उच्यते। अत्र पश्यन्तु, आकारस्य च एकस्यैव ग्रहणात् गृह्यमाणः आकारः ज्ञान एव अवतिष्ठते इति। अर्थस्य अगृह्यमाणत्वात् अर्थः न गृह्यते एव। पश्यतु, अयं नीलः इति आकारः, अयम् आकारः ज्ञाननिष्ठो जातः। तर्हि अर्थ एव नास्ति, अर्थः न गृह्यते एव, तर्हि असत्त्वमेव भवति। अर्थः नास्ति एव। अयं नील इति प्रथमानं ज्ञानमेव भवति। तच्च ज्ञानम् आकारवत् भवति इति।
यदि ज्ञानम् अनुमेयम् इत्युच्यते ज्ञानम् अनुमेयम् इत्युच्यते बाह्यार्थेन ज्ञानम् अनुमेयं भवति एवं किल भाट्टाः वदन्ति ज्ञानं जायते ज्ञानेन ज्ञातता विषये जायते अनया ज्ञाततया ज्ञानम् अनुमीयते इति किल भाट्टप्रक्रिया तत्र वदति ज्ञानं यदि अनुमीयते तत्र ज्ञानं यदा अनुमीयते इति पक्षः तदा बाह्यार्थं विना अनुमान असंभवात् बाह्यार्थः सिद्ध्यति बाह्यार्थः सिद्ध्येत् तत्र वदति ज्ञानमेव एवम् आकारम् आत्मना प्रथते कुतः न प्रत्यक्षस्य तस्यास्ति प्रमाणान्तरतो गतिः संवेद्यत्वाच्च नीलादेः ज्ञानाकारत्वनिश्चयः अर्थान्तरस्य च ग्राह्य लक्षणं न हि युज्यते इति तत्र श्लोकद्वयम् उक्तं किल इदं श्लोकद्वयं स्वयमेव ग्रन्थकारः उपपादयति कथम् इति चेत् ज्ञानमेव एवम् आकारं ज्ञानम् एवमाकारं भवति नीलाकारं पीताकारं ज्ञानं भवति एवमाकारम् इति एकं पदं ज्ञानमेव एवमाकारम् आत्मना प्रथते कुतः आत्मना प्रथते सुप्रकाशम् इति कुतः न प्रत्यक्षस्य तस्यास्ति प्रमाणान्तरतो गतिः अप्रत्यक्षं चेत् ज्ञानं ज्ञानं यदि अप्रत्यक्षं तर्हि प्रमाणान्तरेण न गृह्यते इदं तु अप्रत्यक्षं प्रमाणान्तरेणापि न गृह्यते तर्हि ज्ञानमेव न स्यात् ज्ञानं यदि अप्रत्यक्षं तस्य प्रमाणान्तरतः गतिः नास्ति संवेद्यत्वाच्च नीलादेः ज्ञानाकारत्वनिश्चयः नीलादिकं तावत् संवेद्यते अतः ज्ञानाकारः इति उच्यते यः संवेद्यते सः तस्य आकारः येन संवेद्यते तस्य आकारः कथम् इदं सर्वम् उपपाद्यते पश्यामः अर्थान्तरस्य च ग्राह्य लक्षणं न हि युज्यते यदि नीलाद्याकारः ज्ञानस्य न भवति तर्हि नीलादिकम् अर्थान्तरं भविष्यति ज्ञानापेक्षया भिन्नं भविष्यति ज्ञानापेक्षया भिन्नं यदि भवति नीलादिः तर्हि किम् आयाति ज्ञायते ज्ञानापेक्षया यदि भिन्नं भवति नीलादिः तदा किं भवति ग्राह्यलक्षणं न हि युज्यते ग्राह्यलक्षणम् इति एकं लक्षणं पुनः पुनः अत्र वक्ष्यति तत्र ग्राह्यलक्षणं नाम ग्राह्यस्य यत् लक्षणं तत् लक्षणम् अर्थान्तरस्य पदार्थस्य न भवति इति वदति कथम् इति वयं पश्यामः इदानीं विषयः अत्र अस्माभिः ज्ञातव्यः विषयः कः अस्ति ज्ञानापेक्षया अतिरिक्तः कश्चन विषयः स्वीक्रियते चेत् तस्य ग्राह्यलक्षणं न भवति इति अयम् अंशः अस्माभिः ज्ञातव्यः एतत् श्लोकद्वये अन्यत् सर्वं तु सामान्यतः प्रतिज्ञातं वर्तते यो हि विज्ञानम् अप्रत्यक्षम् इच्छति इदं विवरणं यो हि विज्ञानम् अप्रत्यक्षम् इच्छति तस्य ज्ञानमेव न सिद्ध्येत् प्रमाणान्तराभावात् ज्ञानं तु अप्रत्यक्षं तस्य ज्ञानं कथं सिद्ध्यति प्रत्यक्षं नास्ति इति उच्यते तर्हि प्रमाणान्तरेण ज्ञानं सिद्ध्यति इति वक्तव्यं तथा वक्तुं न शक्यते इति श्लोके उक्तम् अत्र विवरणे तावत् उपादयति अनुमानम् इति चेत् अनुमानम् अस्ति किल ज्ञानं प्रत्यक्षं मास्तु अनुमानेन ज्ञानं सिद्ध्यतु इति चेत् न लिङ्गाभावात् लिङ्गं किमपि नास्ति न तावदर्थः लिङ्गम् अर्थो लिङ्गम् इति ब्रूमः अर्थेन ज्ञानम् अनुमीयते इति ब्रूमः इति चेत् विनापि तेन सुषुप्त्याद्यवस्थायाम् अर्थसद्भाव अभ्युपगमात् तत्र सुषुप्त्याद्यवस्थायां विनापि तेन सुषुप्त्याद्यवस्थायाम् अर्थसद्भाव अभ्युपगमात् तत्र एवं वदति ज्ञानम् अनुमीयते इत्युक्तं
तत्र लिंगम नास्ति इत्युक्तम्। लिंगम नास्ति इत्युक्तम्। अर्थः लिंगम अस्ति किल इति चेत् अर्थः व्यभिचरितः। अर्थेन ज्ञानम् अनुमातव्यं चेत् ज्ञानशून्यकाले अर्थः न भवेत्। एवं किल? धूमेन वह्निः अनुमीयते चेत् वह्निशून्यदेशे धूमो न स्यात्। अत्र तु ज्ञानशून्यकालेऽपि अर्थः वर्तते। सुषुप्तिकाले ज्ञानं तु नास्ति। सुषुप्तिर्नाम ज्ञानाभावः किल? विनापि तेन सुषुप्त्याद्यवस्थायाम् अर्थसद्भावः अभ्युपगम्यते। एवं किल? ये तावत् अर्थः सत्यः इति वदन्ति ते तावत् ज्ञानाधीन अर्थस्य सत्ता इति न वदन्ति। अस्माभिः बहवः विषयाः न ज्ञायन्ते, ते विषयाः न सन्ति वा? सन्त्येव। अर्थव्यवहारो लिङ्गम् इति ब्रूमः। अर्थस्तु सुषुप्त्याद्यवस्थायामपि भवतु, अर्थव्यवहारः लिङ्गम् इति चेत् स हि कादाचित्कं कारणं कल्पयति इति चेत् अर्थव्यवहारः कादाचित्कं कारणं कल्पयति इति ब्रूमः इति चेत् तत्र कादाचित्कं कारणं नाम तत्र अर्थव्यवहारः यदा यदा भवति तदानीं तद्धेतुतया अनित्यं कादाचित्कम् अनित्यं ज्ञानं कल्पयति। इदानीं क्लेशः न भवति। अर्थव्यवहारस्तु सर्वदा न भवति। सुषुप्तिकाले अर्थव्यवहारः अस्ति इति वक्तुं न शक्यते। व्यवहारस्तु सुषुप्तिकाले नास्ति किल? कायिको वा मानसो वा कोऽपि व्यवहारः नास्ति। एवं तु प्राग्व्यवहारात् ज्ञानप्रतिभासो न स्यात्। तर्हि अर्थव्यवहारेण ज्ञानम् अनुमीयते इति चेत् व्यवहारात् पूर्वं ज्ञानस्य प्रतिभासः न स्यात्। व्यवहारात् पूर्वं ज्ञानप्रतिभासः न स्यात्। लोके अव्यवहरन्नपि घटं पश्यन् जानेऽहं घटमिति ज्ञानम् अनुसन्धत्ते इति प्रतीति साक्षिकम्। व्यवहारः भवति चेदेव ज्ञानम् अस्ति इति न। व्यवहारं विनापि ज्ञानं भवति। वाचा कायेन मनसा वा कश्चन न व्यवहरति, परन्तु घटं पश्यामि इति अनुसन्धानं करोति किल? अर्थधर्मः ज्ञानजन्म लिङ्गमिति चेत् न। तत्र वदति ज्ञानं प्रत्यक्षं न अनुमेयं। ज्ञानेन किञ्चित् प्राकट्यं जायते। इदमेव प्राकट्यं ज्ञातता इत्युच्यते। ज्ञानजन्म अर्थधर्मः अर्थनिष्ठो धर्मः कश्चन जायते। तया ज्ञाततया ज्ञानम् अनुमीयते इति चेत् न तत्सद्भावे प्रमाणाभावात् ज्ञातता जायते इत्यत्र किं प्रमाणं? बौद्धमतस्य अनुवादः अतीत अनागतयोश्च अर्थयोः धर्मसम्भवात् अतीताद्यनुमाने ज्ञानसिद्धिर्न स्यात्। दशरथः अतीतः, कल्की तु अनागतः। तत्रापि ज्ञानं जायते। कल्की भविष्यति। कल्की विष्णुयशस्सुतः, कलिकथा कालुष्य कूलङ्कषः। कल्की विष्णुयशस्सुतः। विष्णुयशः नाम कश्चन ब्राह्मणः, तस्य पुत्रत्वेन कल्की भविष्यति इति। तत्र दशरथः आसीत्। दशरथो नाम रथकुञ्जर वाजिमान् दशरथः आसीत्। तत्र तादृशस्थले किं भवति? धर्मः कथं जायते? दशरथ एव नास्ति, कल्की एव नास्ति। इदानीं तत्र ज्ञातता जायते इति कथं वक्तुं शक्यते? आधारः एव नास्ति। अनुमाने ज्ञानसिद्धिः न स्यात्। ज्ञानं सिद्ध्यति इति वक्तुं न शक्यते। तस्माद् अवश्यं विज्ञानं प्रत्यक्षं येषितव्यम्। अतः विज्ञानं तावत् प्रत्यक्षम् इति वक्तव्यम्। एवञ्च तस्यैवायम् आकार इति निष्प्रमाणकः अर्थः। एवञ्च ज्ञानस्यैव अयम् आकारः, नीलाद्याकारः ज्ञानस्यैव आकारः। ज्ञानस्यैव आकारश्चेत् किं जातम् इदानीम्? अर्थः निष्प्रमाणकः इति। किञ्च वेद्यत्वादपि नीलादेः ज्ञानाकारत्वं न हि अनात्मनः नीलस्य पीतवद् वेद्यता संभवति। नीलादेः ज्ञानाकारत्वं वेद्यत्वादपि भवति। यदि नीलाद्याकारः
अनात्मा भवति, ज्ञान भिन्नो न भव, ज्ञान भिन्नो भवति, ज्ञानाभिन्नः। तत्र धर्मधर्मिणोः अभेदः स्वीक्रियते। धर्मधर्मी भावः बौद्धमते नास्ति। नीलाद्याकारः यदि ज्ञानापेक्षया भिन्न स्यात् तर्हि अनुपत्तिः भवति। वेद्यत्वादपि नीलादेर्ज्ञानाकारत्वं न हि अनात्मनो नीलस्य पीतवद् वेद्यता भवति। तत्र नीलः यदि अनात्मा स्वभिन्नः तर्हि वेद्यः न भवति। यथा पीतः वेद्यो न भवति तथा नीलोपि वेद्यः न भवति। अस्य ज्ञानस्य नीलाकारः स्वाभिन्नः यदि न भवति तर्हि स्वाभिन्नः न भवति। यथा पीताकारः न वेद्यते तद्वत् नीलोपि न वेद्येत। यदि च अर्थान्तरं नीलं तथा अस्य किं लक्षणं वेद्यत्वं? ग्राह्यलक्षणं न हि युज्यते इत्यस्य विवरणं। ग्राह्यलक्षणं वेद्यत्वं न भवति अस्य। यदि अर्थान्तरं भवति तस्य वेद्यत्वं न भवति। किं नाम वेद्यत्वम् इति चेत् अर्थत्वलक्षणं स्यात्, सर्वं सर्वस्य वेद्यं स्यात्, व्यवस्था हेतुभावात् अर्थत्वं वेद्यत्वम् इत्युक्तौ सर्वोऽपि बाह्यपदार्थः भवद्रीत्या अर्थ एव। सर्वस्य ज्ञानस्य सर्वोऽपि वेद्यः भवेत्। सर्वस्य ज्ञानस्य सर्वं वेद्यं स्यात्, सर्वं सर्वस्य वेद्यं स्यात्, व्यवस्था हेतुभावात्। अथ हेतुत्वं व्यवस्थापकं तथा नास्ति। तत्र यस्य ज्ञानस्य यो हेतुः सः तस्य ज्ञानस्य विषयः। ययेव अर्थः ज्ञानस्य हेतुः स एव वेद्यः नान्यः इति चेत् न। नेत्रादेरपि वेद्यत्व प्रसंगात् नेत्रं ज्ञानस्य हेतु, ज्ञानस्य नेत्रं विषयः भवतु। सादृश्यं हेतुत्वं च विषयत्वम् इति चेत् तत्र वदति केवल हेतुत्वं नोच्यते, विषयत्वम् इति नोच्यते, सादृश्यमपि अपेक्षितं। न हि नीलार्थः यथा नीलज्ञानेन सदृशः तथा नेत्रं सदृशम् इति वक्तुं शक्यते। अर्थस्तु ज्ञानेन सदृशः, अथ च हेतुः ज्ञानं प्रति। नीलार्थस्तु तथा नास्ति इति चेत् एवमपि समनन्तरप्रत्ययस्य हेतुत्वात् विज्ञानत्वेन च सादृश्यात् विषयत्वं स्यात् इति। तत्र अधिपति सहकारी आलम्बन समनंतर प्रत्ययाश्चत्वारः ज्ञानोत्पत्ति हेतवः इति तेषां वाक्यं, बौद्धानां वाक्यं। तत्र समनंतर प्रत्ययो नाम पूर्व प्रत्ययः। अनंतर शब्दः अव्यवहित पूर्वमपि वदति, अव्यवहित उत्तरमपि वदति। तत्र समनंतर प्रत्ययः सदृशाय वर्तते। पूर्व ज्ञानम् उत्तरोत्तर ज्ञानं प्रति कारणं किल। तत्र अव्यवहित पूर्व ज्ञानं ज्ञानत्वेन सदृशं वर्तते, हेतुश्च वर्तते। हेतुत्वं सादृश्यम् उभयमपि अव्यवहित पूर्व ज्ञाने वर्तते इति कृत्वा द्वितीय ज्ञानस्य पूर्व ज्ञानं विषय स्यात् इति उच्यते। अत्र सादृश्यं हेतुत्वं च विषयत्वम् इति पूर्वपक्षः कृतः किल। पूर्वपक्षिणः आशयः कः? विषय नीलाकारः ज्ञाने वर्तते, पीताकारः नास्ति। नीलस्य विषयस्य ज्ञानस्य च सादृश्यम् अस्ति इति सः वदति। वक्तुः आशयः कः चेत् अग्रे वक्ष्यते। अहं साधारणतया वदामि, आकारः अयं नीलाकारः एव सादृश्यम्। अयम् आकारः नीलेऽप्यस्ति, ज्ञानेऽप्यस्ति। पीताकारस्तु पीतपदार्थे अस्ति परन्तु ज्ञाने नास्ति। अतः यथा नीलमिति किल ज्ञानं भवति, पीतमिति ज्ञानं न भवति। पीतमिति ज्ञाने पीताकारः भवतु। एवञ्च विषयः अतिरिक्तः कश्चन स्वीक्रियते, तस्य विषयस्य यः विषयस्य तद्विषयक ज्ञानस्य च आकारेण सादृश्यम् इति मत्वा प्रश्नः। परन्तु बौद्धस्तु एतत् सर्वं नाङ्गीकरोति किल। तस्य पूर्वपक्षी एवं वदति चेत् तत्र वदति
अथ असाधारणेन विषयाकारेण सादृश्यं विषयलक्षणं विषयाकारेण सादृश्यं नास्ति यः असाधारणः विषयाकारः तेन सादृश्यं वक्तव्यम् इति चेत् तत्र समाधानं वदति ज्ञानत्वं हि सर्वज्ञानसाधारणं नीलाद्याकारस्तु केषाञ्चिदेव असाधारणः तेन तदाकारेण सादृश्यं विषयत्वम् इति तदेव उपपादयति परन्तु ज्ञानत्वं सर्वज्ञानेषु वर्तते समनन्तरप्रत्यये ज्ञानत्वेन सादृश्यं वर्तते परन्तु नीलाद्याकारः केषाञ्चिदेव ज्ञानानां सादृश्यं केषाञ्चित् ज्ञानानाम् इदं वैसादृश्यं भवति अतः नीलाद्याकारेण सादृश्यमेव विवक्षितम् इति चेत् एवमपि धारावाहिकेषु पूर्वम् उत्तरस्य विषयः स्यात् धारावाहिकज्ञानेषु अयं घटः इति ज्ञानस्थले द्वितीयज्ञाने पूर्वज्ञानसादृश्यं वर्तते धारावाहिकेषु पूर्वम् उत्तरस्य विषयः स्यात् पूर्वज्ञानं हेतुरपि वर्तते उत्तरज्ञानं प्रति भवन्मतरीत्या पूर्वज्ञानम् उत्तरज्ञानस्य हेतुः समनन्तरप्रत्ययः हेतुः पूर्वज्ञानम् उत्तरज्ञानस्य हेतुरस्ति पूर्वज्ञानस्य यः आकारः स एव आकारः उत्तरज्ञानेऽपि अस्ति विषयाकारेण सादृश्यमपि वर्तते इति कृत्वा धारावाहिकेषु पूर्वम् उत्तरस्य विषयः स्यात् उभयोः नीलरूपत्वात् हेतुत्वाच्च स्यान्मतं स्वः वदामि वा